गणपति प्रार्थना घनपाठः। ॐ श्री गुरुभ्यो नमः। हरि ओम्। गणानां त्वा गणपतिं हवामहे, कविं कवीनाम् उपमश्रवस्तवम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीद सादनम्। गणानां त्वा गणानां त्वा गणपतिं त्वा गणानां त्वा गणपतिं त्वा गणपतिं हवामहे। गणपतिं त्वा गणपतिं हवामहे। गणपतिं हवामहे। गणपतिं हवामहे। गणपतिं हवामहे। गणपतिं हवामहे। कविं कविं हवामहे। कविं कविं हवामहे। कविं कविं हवामहे। गणपतिं हवामहे। कविं गणपतिमिति गणपतिं हवामहे। कविं हवामहे। कविं कवीनां कविं हवामहे। कविं कवीनां कवीनाम् उपमश्रवस्तमम्। कवीनाम् उपमश्रवस्तमम्। कवीनाम् उपमश्रवस्तमम्। उपमश्रवस्तमम्। कवीनाम् उपमश्रवस्तमम्। उपमश्रवस्तममित्युपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणस्पत आपते ब्रह्मणो ब्रह्मणस्पत आपते ब्रह्मणो ब्रह्मणस्पत पतापते पदानो न आपते पदानः आनो नानः शृण्वन्नानः न शृण्वन्नो न शृण्वन्नोतिभिः शृण्वन्नो न शृण्वन्नोतिभिः शृण्वन्नोतिभिः सीदोतिभिः शृण्वन्नोतिभिः सीद
रूतिभिः सीद सीदोतिभिः रूतिभिः सीद साधनगम् साधनग्नु सीदोतिभिः रूतिभिः सीद साधनम् ऊतिभिरित्यूतिभिः सीद साधन साधनगम् सीद सीद साधनगम् साधनगम् सीदोतिभिः रूतिभिः सीद साधनम् ऊतिभिरित्यूतिभिः सीद साधनगम् सीद सीद साधनगम् सीद सीद साधनम् साधनमिति साधनम् गणपति प्रार्थन घनपाठः। ॐ श्री गुरुभ्यो नमः। हरि ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमश्रवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीद सादनम् गणानां त्वा गणपतिं त्वा गणानां त्वा गणपतिं त्वा गणपतिं हवामहे गणपतिं त्वा गणपतिं हवामहे गणपतिं हवामहे गणपतिं हवामहे गणपतिं हवामहे गणपतिं हवामहे कविं कविं हवामहे कविं कविं हवामहे कविं कविं हवामहे गणपतिं हवामहे कविं गणपतिमिति गणपतिं हवामहे कविं हवामहे कविं कवीनां कविं हवामहे कविं कवीनां कवीनामुपमश्रवस्तमं उपमश्रवस्तमं उपमश्रवस्तममित्युपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं
ज्येष्ठराजमिति ज्येष्ठराजम् ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते ब्रह्मणो ब्रह्मणां ब्रह्मणस्पते ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणस्पत आपते ब्रह्मणो ब्रह्मणस्पत आपते ब्रह्मणो ब्रह्मणस्पत पतापते पदानो न आपते पदानः आनो नान शृण्वन् शृण्वन्नान शृण्वन् न शृण्वन् शृण्वन्नो न शृण्वन्नोतिभिरोतिभिः शृण्वन्नो न शृण्वन्नोतिभिः शृण्वन्नोतिभिः रोतिभिः शृण्वन् शृण्वन्नोतिभिः सीद सीदोतिभिः शृण्वन् शृण्वन्नोतिभिः सीद ऊतिभिः सीद सीदोतिभिः रोतिभिः सीद साधनगम् साधनग्नु सीदोतिभिरूतिभिः सीद साधनम् ऊतिभिरित्यूतिभिः सीद साधन साधनगम् सीद सीद साधनकं साधनगम् सीदोतिभिः रोतिभिः सीद साधनम् ऊतिभिरित्यूतिभिः सीद साधनगम् सीद सीद साधनकं सीद सीद साधनम्